शम्बरारिर्मनसि जः कुसुमेषुरनन्यजः पुष्पधन्वा रतिपतिर्मकरध्वज आत्मभूः अरविन्दमशोकं च चूतं च नवमल्लिका नीलोत्पलं च पञ्चैते पञ्चबाणस्य सायकाः उन्मादनस्तापनश्च शोषणस्तम्भनस्तथा संमोहनश्च कामस्य पञ्चबाणाः प्रकीर्तिताः ब्रह्मसूर्विश्वकेतुः स्यादनिरुद्ध उषापतिः लक्ष्मीः पद्मालया पद्मा कमला श्रीरहरिप्रिया इन्दिरा लोकमाता मा क्षीरोदतनया रमा भार्गवी लोकजननी क्षीरसागरकन्यका शङ्खो लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनः कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापश्चार्ङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम् अश्वाश्च शैभ्य सुग्रीव मेघपुष्पबलाहकाः सारथिर्दारुको मन्त्री ह्यद्धवश्चानुजो गदः गरुत्मान् गरुडस्तार्क्ष्यो वैनतेयः खगेश्वरः नागान्तको विष्णुरथः सुपर्णः पन्नगाशनः शम्भुरीशः पशुपतिः शिवः शूली महेश्वरः ईश्वरः शर्व ईशानः शङ्करश्चन्द्रशेखरः भूतेशः खण्डपरशुर्गिरीशो गिरिशो मृडः मृत्युञ्जयः कृत्तिवासाः पिनाकी प्रमथाधिपः उग्रः कपर्दी श्रीकण्ठः शितिकण्ठः कपालभृत् वामदेवो महादेवो विरूपाक्षस्त्रिलोचनः कुशानुरेताः सर्वज्ञो धूर्जटिर्नीललोहितः हरस्मरहरो भर्गस्त्र्यम्बकस्त्रिपुरान्तकः गङ्गाधरोऽन्धकरिपुः क्रतुध्वंसी वृषध्वजः व्योमकेशो भवो भीमः स्थाणुरुद्र उमापतिः अहिर्बुध्न्योऽष्टमूर्तिश्च गजारिश्च महानटः कपर्दोऽस्य जटाजूटः पिनाको जघवं धनुः प्रमथास्युः पारिषदाः ब्राह्मीत्याद्यास्तु मातराः।